अथाष्टपञ्चाशः सर्गः। स दृष्ट्वा लक्ष्मणम् दीनम् शून्यम् दशरथात्मजः पर्यपृच्छत धर्मात्मा वैदेहीमागतम् विना प्रस्थितम् दण्डकारण्यम् यामामनुजगामः क्व सा लक्ष्मण वैदेहीयाम् हित्वा त्वमिहागतः राज्यभ्रष्टस्य दीनस्य दण्डकान् परिधावतः क्व सा दुःखसहाया मे वैदेही तनुमध्यमा याम् विना नोत्सहे वीरमुहूर्तमपि जीवितुम् क्व सा प्राणसहाया मे सीता सुरसुतोपमा पतित्वममराणाम् हि पृथिव्याश्चापि लक्ष्मण विना ताम् तपनीयाभाम् नेच्छेयम् जनकात्मजा कच्चिज्जीवति वैदेही प्राणैः प्रियतरा मम कच्चित्प्रव्राजनम् वीर न मे मिथ्या भविष्यति सीतानिमित्तम् सौमित्रे मृते मयि गते त्वयि कच्चित् सकामा कैकेयी सुखिता सा भविष्यति सपुत्रराज्याम् सिद्धार्थाम् मृतपुत्रा तपस्विनी उपस्थास्यति कौसल्या कच्चित् सौम्येन कैकेयीम् यदि जीवति वैदेही गमिष्याम्याश्रमम् पुनः संवृत्ता यदि वृत्ता सा प्राणाम् त्यक्ष्यामि लक्ष्मण यदि मामाश्रमगतम् वैदेही नाभिभाषते पुरः प्रहसिता सीता विनशिष्यामि लक्ष्मण ब्रूहि लक्ष्मण वैदेही यदि जीवति वा न वा त्वयि प्रमत्ते रक्षोभिर्भक्षिता वा तपस्विनी सुकुमारी च बाला च नित्यम् च दुःखभागिनी मद्वियोगेन वैदेही व्यक्तम् शोचति दुर्मनाः सर्वथा रक्षसा तेन जिह्मेन सुदुरात्मना वदता लक्ष्मणेत्युच्चैस्तवापि जनितम् भयम् श्रुतश्च मन्ये वैदेह्या सस्वरः सदृशो मम त्रस्तया प्रेषितस्त्वम् च द्रष्टुम् माम् शीघ्रमागतः सर्वथा तु कृतम् कष्टम् सीतामुत्सृजता वने प्रतिकर्तुम् नृशंसानाम् रक्षसाम् दत्तमन्तरम् दुःखिताः खरघातेन राक्षसाः पिशिताशनाः तैः सीता निहता घोरैर्भविष्यति न संशयः अहोऽस्मि व्यसने मग्नः सर्वथा रिपुनाशना किम् त्विदानीम् करिष्यामि शङ्के प्राप्तव्यमीदृशम् इति सीताम् वरारोहाम् चिन्तयन्नेव राघवः आजगाम जनस्थानम् त्वरया सह लक्ष्मणः विगर्हमाणोऽनुजमार्तरूपम् क्षुधाश्रमेणैव पिपासया च विनिश्वसञ्छुष्कमुखो विषण्णः प्रतिश्रयम् प्राप्य समीक्ष्य शून्यम् स्वमाश्रमम् स प्रविगाह्य वीरो विहारदेशाननुसृत्य कांश्चित् एतत्तदित्येव निवासभूमौ प्रहृष्टरोमा व्यथितो बभूव। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 58 सर्गः।